ॐ दुर्गादेवे नमः दुर्गाष्टकस्तोत्र कात्यायनी महामाये खड्गबाणधनुर्धरे खड्गधारिणी चण्डी दुर्गादेवी नमोऽस्तु ते सुते काली वासुदेव सहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी नमस्तुते योगनिद्रे मानिद्रे योगमाये महेश्वरी योगसिद्धिकरिशुद्धे दुर्गादेवी नमोस्तु ते शङ्खचक्रगदापाणे शार्गजायत बाहवे पीताम्बरदरे धन्ये दुर्गादेवी नमोस्तु ते ऋग्यजुस्सामथर्वण श्चतुसावन्तलोकिनि ब्रह्मस्वरूपिणी ब्राह्मी दुर्गादेवी नमस्तुते वृष्णीनां कुलसम्भूते विष्णुनाथसहोदरी वृष्णिरूपधरे धन्ये दुर्गादेवी नमस्तुते सर्वज्ञे सर्वज्ञे सर्वे सर्वे शि सर्वमृतजटाभारे दुर्गादेवी नमस्तु ते अष्टबाहुमहासत्वे अष्टमी नवमी प्रिये अट्टहस प्रिये भद्रे दुर्गादेवी नमस्तु ते दिर् दुर्गाष्टकमिदं पुण्यं भक्तितोयपठे नरः सर्वकामवाप्नोति दुर्गालोकं स गच्छति